श्रीदुर्गा देव्यै नमः। वस्त्र तन्तु संतान संयुक्तं कलाकौशल कल्पितं सर्वाङ्गा करणं श्रेष्ठं वसनं दीयता इदं वस्त्रं। यमाश्रित्य महादेवो जगत्संहारकः तस्यैते सर्वे कान्ये कल्पयां उत्तरीयकम् इदम् उत्तरीयवस्त्रं धनकार्यक्रमान्तविकाराय जगजगदाधने महाघोराय योनिकोटिप्रवृताय वृत्कार्य जगदग्रत्रोगिन्ये ॐ ह्रीं भगवते श्रीदुर्गादेव्यै नमः। ओम सौवर्णादि अलङ्कारं कङ्कणादि विभूषितं हारकेयूर युक्तानि नूपुराणि देहाङ्गे इदम् अलङ्कारं साम्प्रदायिकवाङ्गविभागाय भद्रकाले सर्वदक्षिणोपिन्यं ह्रीं भगवते श्रीदुर्गादेव्यै नमः। धूपं दीपं च। गोकुलं कृत संयुक्तं नानाभक्षैश्च संयुक्तं दश ओम ओम मार्तण्ड मण्डलान्तस्थं चन्द्र बिम्बाग्नि तेजसं निधानन्दे दीपोऽयं निर्मितस्तव भक्तितः एषः ओम गोकुलं घृतसंयुक्तं नानाभक्षैश्च संयुतं दशाङ्गं ग्रह्यतां रूपं दुर्गे देवी नमोस्तुते। सदुपस्ताङ्कायतनान्तविदाराय जगन्नाथने महागौराय योगिकोटिकृताय कार्ये सर्वतक्षेत्रपुण्यं ह्रीं भगवते श्रीदुर्गा देव्यै नमः। दीपम् ॐ ओम मार्तण्ड मण्डलान्तस्थं चन्द्रबिम्बाग्नि तेजसं निधानं देव दीपोऽयं निर्मितस्तव भक्तितः एषः दीपस्ताङ्कायत्तभान्तविवाराय दक्षिजगविनाशिने महाघोराय योगिनिकोटिप्रवृत्ताय पटकाल्ये सर्वदत्तस्वरूपिण्यो ह्रीं भगवते श्रीदुर्गा देव्यै नमः। यूट्यूब पर लाइव। ओम परमानंद सौरभ्यां परिपूर्ण दिगंबरम गृह परिपूर्ण कृपया जगदम्बिके इदं सुगन्धि द्रव्यं तां दायितवां गौरिवार कोटिप्रवृत्ताये भद्रकाल्ये सर्वशक्तेश्वरमन्यो मणि भगवते श्रीदुर्गा देव्यै नमः। कर्पूरदीप ॐ मार्गं ॐ तं।